नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरल चलच्चित्रनिर्मातारनिर्वाचने चलच्चित्रनिर्मातुः सान्द्रा തോമസ് महोदयायाः निर्वाचनपत्रिका वरणाधिकारी निरस्यति स्म। अध्यक्ष ट्रेषरर एक्सिक्यूटिव स्थानेषु च सा पत्रिकाः समर्पयत्। मत्सरार्थिनां निर्वाचने आवश्यक चलच्चित्रसङ्ख्यायां सा पर्याप्ता न भवतीति वरणाधिकारी जी सुरेश कुमार प्रास्तौत्। यदि स्वतन्त्रनिर्माता इति रूपे निर्मितानां त्रयाणां चलच्चित्राणां सेन्सर् सर्टिफिकेट् आवश्यकम् इति व्यवस्थायाः पश्चात्तले एव अस्याः स्थानार्थित्वं वरणाधिकारी निरस्यति स्म। एतदर्थं न्यायालयं प्रति प्राप्तुम् अस्याः अवकाशः अस्तीति च सः न्यवेदयत्। अस्मिन् मासे 14 दिने एव निर्वाचनदिनं। छत्तीसगढ़ राज्ये धर्मपरिवर्तननियमं विरुध्य शक्तियुक्तनियमनिर्माणे सर्वकारः पद्धतिम् आविष्करोति। विधानसभायाः शैत्यकालसम्मेलने नियमभेदगतिः अवधारयेत्। यदि प्राबल्ये भवेत् तर्हि कठिनतमनिर्णयान् कर्तुं रक्षिपुरुषेभ्यः अवसरं लभेयुः। निर्बन्धितधर्मपरिवर्तने अतिबृहद्दण्डनियमक्रमः सम्मेलने आगच्छेत् इति आभ्यन्तरमन्त्री श्री विजय शर्मा सूचितवान्। धन्यवादः।